श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणाम् ब्रह्मणस्पतानः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उदामृतध्वस्यशानः यदन्नेनाधिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः आदोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्तौ दयेत् पुरुषः आदोऽस्येहाद्भवात् पुनः ततो विश्वं व्यक्रामद् शासनानशने अभि तस्मात् विराडजायत विराजो अधिपूरुषः सजाधो अत्यरिच्छथ पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वतः वसन्तो अस्यासीधाज्यम् ग्रीष्मयुग्मः शरद्दविः सप्तास्यासन् परितयः त्रिसप्तः समिधः कृताः देवायत्यघ्यन्तन्वानाः अभत्नन् पुरुषं पशुं तैयज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मादिज्ञात् सर्वोदः सरसस्सामानि जग्झुरे छन्दागुंसि जग्झुरे तस्माद् यथस्तस्मानजायत तस्मादश्वा अजायन्त ये केशो भयादतः गावोह जग्झुरे तस्माद् तस्माज्जाता अजावयः यत्पुरुषं व्यततुः कथिताभ्यकल्पयन् सुखं किमस्य गौ बाहु काभूरूपादा उच्चयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य त्वैश्चः अभ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मघादेन्द्रस्याग्निश्च प्राणात् वायुरजायत नाभ्याम् आसीदन्तरिक्षम् शेष्णोद्यौ समवर्तत तभ्याम् भूमिर्दधस्तोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदनि यदास्ते दाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्चतस्रजः तमेवं विद्वान्नमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानस्य चन्त यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भूतपृथिवैरसाक्ष विश्वकर्मणः समवर्तताधे
तस्य त्वष्टा विततद्रूपमेधि तत्पुरुषस्य विश्ववाचानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते दाता पुरस्ताद्यमुता जहार शक्रप्रविद्वान् प्रतिशश्चतस्रतः त्वमेवं विद्वान्नमृत इह भवते नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानस्य सन्त यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भूतपृथिव्यैरसाक्ष विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विततद्रूपमेधि तत्पुरुषस्य विश्ववाचानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान्नमृत इह भवते नान्यः पन्था विद्यते ह्यनाय प्रजापतिश्चर्तिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य देहा परिजानन्ति योनिम् नरेर्थेनां पदमिच्छन्ति वेदसः यो देवेभ्यः दपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वसः हरेश्च ते लक्ष्मेश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीर्स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु बेषजम् षण्णोऽस्तु धिपते चतुष्पते ॐ शान्तिः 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 सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषं तद्विश्वमुपजीवते हरिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाग्नेहं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म नारायणः परः नारायणपरोध्यानाध्यानं नारायणः परः यस्य किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं संततं जलाविष्टं भक्त्याघोषसन्निभं तस्यान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महारग्निर्विश्वार्थिर्विश्वतोमुखः मोक्षभग्भवदन्तच्छन्नाहारमजरकविः पंचघोर्दमदस्यायैरश्मयस्तस्य सन्ततः सन्स्थापयतु स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखान्योऽर्थानस्कृतः नीलतो यद्मध्यस्थाभिल्लेखे भवाश्वरः एवारशूकवत्तन्वे भीताभास्वरूपमा तस्याः शिखाया मध्ये परमात्मानस्कृतः स ब्रह्म स शिवः स हरिसेन्द्र प्रोक्षरः परमेश्वराः हृदं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम्
श्री गणेश पाहि मां जय गणेश रक्ष मां श्री गणेश पाहि मां जय गणेश रक्ष मां श्री गणेश पाहि मां जय गणेश रक्ष मां जय गणेश जय गणेश जय गणेश रक्ष मां जय गणेश जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश जय गणेश पाहि मां लंबोदर गौरी सुत श्री गणेश पाहि मां लंबोदर गौरी सुत श्री गणेश पाहि मां मंगलकर संकट हर श्री गणेश रक्ष मां मंगलकर संकट हर श्री गणेश रक्ष मां जय गणेश जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश जय गणेश रक्ष मां जय गणेश जय गणेश जय गणेश रक्ष मां श्री गणेश पाहि मां जय गणेश रक्ष मां श्री गणेश पाहि मां जय गणेश रक्ष मां जय गणेश जय गणेश जय गणेश पाहि मां लंबोदर गौरी सुत श्री गणेश पाहि मां मंगलकर संकट हर श्री गणेश रक्ष मां जय गणेश जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश जय गणेश रक्ष मां श्री गणेश पाहि मां जय गणेश रक्ष मां साक्षात् परब्रह्मचारी गुरुवंदना
साई राम।
सहारे आओ साई प्यारे बिन कौन सहारे आओ साई प्यारे समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।